श्री लक्ष्मी गायत्री मंत्र स्तुति श्री लक्ष्मी कल्याणी कमला कमलालया पद्मा मामकचेतस सद्मणि हृत्पद्मे वसतु विष्णुना साकम् तत्सदो श्रीमिति पदैश्चतुर्भिर्चतुरागमैः चतुर्मुखस्तुता मह्यम् इन्दिरेष्टं प्रयच्छतु सच्चित् सुखत्रयी मूर्ति सर्वपुण्यफलात्मिका सर्वेश महिषी मह्यम् इन्दिरेष्टं प्रयच्छतु विद्या वेदान्त सिद्धान्त विवेचन विचारजा विष्णुस्वरूपिणी मह्यम् इन्दिरेष्टं प्रयच्छतु तुरीयाद्वैत विज्ञान सिद्धि सत्त्वास्वरूपिणी सर्वतत्त्वमयी मह्यम् इन्दिरेष्टं प्रयच्छतु वरदाभयदाम्बोजधरपाणि चतुष्टया वागीसजननी मह्यम् इन्दिरेष्टं प्रयच्छतु रेचकैः पूरकैः पूर्णकुम्भकैः पूतदेहिभिः मुनिभिर्भाविता मह्यम् इन्दिरेष्टं प्रयच्छतु नित्यक्षरमुपासन्तो यत्प्रसादेन सन्ततिम् कुलस्य प्राप्नुयुर्मह्यम् इन्दिरेष्टं प्रयच्छतु यन्त्रमन्त्रक्रिया सिद्धिरूपा सर्वसुखात्मिका यजनादिमयी मह्यम् इन्दिरेष्टं प्रयच्छतु भगवत्यच्युते विष्णौ अनन्ते नित्यवासिनी भगवत्यमला मह्यम् इन्दिरेष्टं प्रयच्छतु कोविप्रवेद सूर्याग्नि गंगा बिल्वसुवर्णगा सालग्राममयी मह्यम् इन्दिरेष्टं प्रयच्छतु देवता देवतानां च क्षीरसागर संभवा कल्याणी भार्गवी मह्यम् इन्दिरेष्टं प्रयच्छतु वक्तियो वचसा नित्यं सत्यमेव न चानृतम् तस्मिन् या रमते मह्यम् इन्दिरेष्टं प्रयच्छतु स्यमन्तकादिमणयो यत्प्रसादाङ्ककांशकाः अनन्तविभवा मह्यम् इन्दिरेष्टं प्रयच्छतु धीराणां व्यासवाल्मीकि पूर्वाणां वाचकं तपगा यत्प्राप्तिफलकं मह्यम् इन्दिरेष्टं प्रयच्छतु मगानुभावैर्मुनिभिः मगाभागैस्तपस्विभिः आराध्य प्रार्थिता मह्यम् इन्दिरेष्टं प्रयच्छतु हिमाचलसुता वाणी सख्य सौभाग्यलक्षणा या मूलप्रकृतिर्मह्यम् इन्दिरेष्टं प्रयच्छतु धिया भक्त्या धिया वाचा तपःशौचक्रियार्जवैः सद्भिः समर्चिता मह्यम् इन्दिरेष्टं प्रयच्छतु योगेन कर्मणा भक्त्या श्रद्धया श्रीसमाप्यति सद्यशौचपरैर्मह्यम् इन्दिरेष्टं प्रयच्छतु योगक्षेमौ सुखादीनां पुण्यजानां निजार्थिने तदादिदयया मह्यम् इन्दिरेष्टं प्रयच्छतु न शरीराणि चेतांसि करणानि सुखानि च यदधीनानि सा मह्यम् इन्दिरेष्टं प्रयच्छतु प्रज्ञामायुर्बलं वित्तं प्रजामारोग्यमीशता यशः पुण्यं सुखं मह्यम् इन्दिरेष्टं प्रयच्छतु चोरारुव्यालरोगार्णग्रहपीडानिवारिणी अनीतिरभयं मह्यम् इन्दिरेष्टं प्रयच्छतु दयामासुतवात्सल्यं दाक्षिण्यं सत्यशीलतां नित्यं यावगते मह्यम् इन्दिरेष्टं प्रयच्छतु या देव्यव्याजकरुणा या जगज्जननी रमा स्वतन्त्रशक्तिर्या मह्यम् इन्दिरेष्टं प्रयच्छतु ब्रह्मण्यः सुब्रह्मण्योक्तं गायत्यक्षरसंहिताम्
इष्टसिद्धिर्भवे नित्यं पठतामिन्दिरास्तुतिम् इति श्रीलक्ष्मी गायत्री मंत्रस्तुति नाम स्तोत्रम् संपूर्णम्।